ओम नमो भगवते वासुदेवाय। अथ नवमोऽध्यायः। श्रीशुक उवाच। अंशुमांश्च तपस्तेपे गंगानयनकाम्यया कालं महान्तं नाशक्नोत् ततः कालेन संस्थितः दिलीपः तत्सुतस्तद्वत् अशक्तः कालमेयिवान् भगीरथस्तस्य पुत्रस्तेपे ससुमहत्तपः दर्शयामास तं देवी प्रसन्ना वरदास्मिते इत्युक्तः समभिप्रायं शशंसावनतो नृपः कोऽपि धारयिता वेगं पतन्त्या मे महीतले अन्यथा भूतलं भित्वा नृपयास्ये रसातलं किं चाहं न भुवं यास्ये नरा मय्या मृजन्त्यघं मृजामि तदघं कुत्र राजंस्तत्र विचिन्त्यतां। भगीरथ उवाच। साधवो न्यासिनः शान्ता ब्रह्मिष्ठा लोकपावनाः हरन्त्यघं ते अङ्गसङ्गात् तेष्वास्ते ह्यगभिधरिः धारयिष्यति ते वेगं रुद्रस्त्वात्मा शरीरिणां यस्मिन्नोतमिदं प्रोतं विश्वं शाटीव तन्तुषु। इत्युक्त्वा स नृपो देवं तपसा तोषयच्छिवं कालेनाल्पीयसा राजन् तस्येषः समतुष्यत। तथेति राज्ञाभिहितं सर्वलोकहितः शिवः दधारावहितो गङ्गां पादपूतजलां हरेः। भगीरथः स राजर्षिः निन्ये भुवनपावनीं यत्र स्वपितॄणां देहा भस्मीभूताः स्म शेरते रथेन वायुवेगेन प्रयान्तमनुधावती देशान् पुनन्ती निर्दग्धान् आसिञ्जत्सगरात्मजान् यज्जलस्पर्शमात्रेण ब्रह्मदण्डहता अपि सगरात्मजा दिवं जग्मुः केवलं देहभस्मभिः। भस्मीभूताङ्गसङ्गेन स्वज्ञाताः सगरात्मजाः किं पुनः श्रद्धया देवीं ये सेवन्ते धृतव्रताः। न ह्येतत् परमाश्चर्यं स्वर्धुन्या यदि होदितम् अनन्तचरणां भोजप्रसूताय भवच्छिदः सन्निवेश्यमनो यस्मिन् श्रद्धया मुनयो मलाः त्रैगुण्यं दुस्त्यजं हित्वा सद्यो यातास्तदात्मतां। श्रुतो भगीरथा जज्ञे तस्य नाभोपरोऽभवत् सिन्धुद्वीपस्ततस्तस्मात् अयुतायुस्ततोऽभवत् ऋतुपर्णो नलसखो यो अश्वविद्यामयान्नलात् दत्त्वाक्षहृदयं चास्मै सर्वकामस्तु तत्सुतः। ततः सुदासः तत्पुत्रो मदयन्ती पतिर्नृप आहुर्मित्रसहं यं वै कल्माषाङ्घ्रिमुतः क्वचित् वसिष्ठशापाद्रक्षोऽभूत् अनपत्यः स्वकर्मणा। राजोवाच। किं निमित्तो गुरोशापः सौदासस्य महात्मनः एतत् वेदितुमिच्छामः कथ्यतां नरहो यदि। श्रीशुक उवाच। सौदासो मृगयां किञ्चिच्चरन् रक्षो जघानः मुमोच भ्रातरं सोऽथ गतः प्रतिचिकीर्षया। स चिन्तयन्नघं राज्ञः सूदरूपधरो गृहे गुरवे भोक्तुकामाय पक्त्वा निन्ये नरामिषं परिवेक्ष्यमाणं भगवान् विलोक्याभक्ष्यमञ्जसा राजानमशपत् क्रुद्धो रक्षो ह्येवं भविष्यसि। रक्षः कृतं तद्विदित्वा चक्रे द्वादशवार्षिकं सोऽप्यपोऽञ्जलिनादाय गुरुं शप्तुं समुद्यतः। वारितो मदयन्त्यापोरुषतीः पादयोर्जहौ दिशः खमवनीं सर्वं पश्यन् जीवमयं नृपः। राक्षसंभावमापन्नः पादे कल्माषतां गतः व्यवायकाले ददृशे वनौको दम्पती द्विजौ क्षुधार्तो जगृहे विप्रं तत्पत्न्याः कृतार्थवत्। न भवान् राक्षसः साक्षात् इक्ष्वाकूणां महारथः मदयन्त्याः पतिर्वीर नाधर्मं कर्तुमर्हसि। देहि मे अपत्यकामाय अकृतार्थं पतिं द्विजम्
देहोऽयं मानुषो राजन् पुरुषस्याखिलार्थदः तस्मादस्य वधो वीर सर्वार्थवध उच्यते। एष हि ब्राह्मणो विद्वांस्तपः शीलगुणान्वितः आरिराधयिषुर्ब्रह्म महापुरुषसंज्ञितं सर्वभूतात्मभावेन भूतेष्वन्तर्हितं गुणैः। सोऽयं ब्रह्मर्षिवर्यस्ते राजर्षिप्रवराद्विभो कथमर्हति धर्मज्ञ वधं पितुरिवात्मजः। तस्य साधोरपापस्य भ्रूणस्य ब्रह्मवादिनः कथं वधं यथा बभ्रोः मन्यते सन्मतो भवान्। यद्ययं क्रियते भक्षः तर्हि मां खाद पूर्वतः न जीविष्ये विना येन क्षणं च मृतकं यथा। एवं करुणभाषिण्या विलपन्त्या अनाथवत् व्याघ्रः पशुमिवा खादत् सौदासः शापमोहितः। ब्राह्मणी वीक्ष्य दिधिषुं पुरुषादेन भक्षितं शोचन्त्यात्मानमुर्वीशम् अशपत् कुपिता सती। यस्मान्मे भक्षित पापकामार्तायाः पतिस्त्वया तवापि मृत्युराधानादकृतप्रज्ञ दर्शितः। एवं मित्रसहं शप्त्वा पतिलोकपरायणा तदस्थीनि समिद्ध्यग्नौ प्रास्य भर्तुर्गतिं गता। विशापो द्वादशाब्दान्ते मैथुनाय समुद्यतः विज्ञाय ब्राह्मणी शापं महिष्या सनिवारितः। तत ऊर्ध्वं सतत्याज स्त्रीसुखं कर्मणा प्रजाः वसिष्ठस्तदनुज्ञातः मदयन्त्यां प्रजामधात्। सा वै सप्तसमागर्भम् अबिभ्रन्न व्यजायत जघ्ने अश्मनोदरं तस्याः सोऽश्मकस्तेन कथ्यते। अश्मकान्मूलको जज्ञेयः स्त्रीभिः परिरक्षितः नारीकवच इत्युक्तो निक्षत्रे मूलकोऽभवत्। ततो दशरथस्तस्मात् पुत्र ऐडविडस्ततः राजा विश्वसहो यस्य खट्वाङ्गश्चक्रवर्त्यभूत्। यो देवैः अर्थितो दैत्यान् अवधीद्युधि दुर्जयः मुहूर्तमायुर्ज्ञात्वैत्य स्वपुरं सन्दधे मनः। न मे ब्रह्मकुलात् प्राणाः कुलदैवान्न चात्मजाः न श्रियो न महीराज्यं न दाराश्चातिवल्लभाः। न बाल्येऽपि मतिर्मह्यम् अधर्मे रमते क्वचित् नापश्यमुत्तमश्लोकादन्यत् किञ्चन वस्त्वहं। देवैः कामवरो दत्तो मह्यं त्रिभुवनेश्वरैः न वृणे तमहं कामं भूतभावनभावनः। ये विक्षिप्तेन्द्रियधियो देवास्ते सुहृदि स्थितं न विन्दन्ति प्रियं शश्वदात्मानं किमुतापरे। अथेशमायारचितेषु सङ्गं गुणेषु गन्धर्वपुरोपमेषु रूढं प्रकृत्यात्मनि विश्वकर्तुः भावेन हित्वा तमहं प्रपद्ये। इति व्यवसितो बुद्ध्या नारायणगृहीतया हित्वान्यभावमज्ञानं ततः स्वं भावमाश्रितः। यत् तद्ब्रह्मपरं सूक्ष्मम् अशून्यं शून्यकल्पितं भगवान् वासुदेवेति यं गृह्णन्ति हि सात्वताः। श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे नवमस्कन्धे सूर्यवंशानुवर्णने नवमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।